श्रीमन्महागणाधिपतये नमः। श्रीवेदपुरुषाय नमः। श्रीगुरुचरणकमलेभ्यो नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। सर्वेभ्यो देवीदेवताभ्यो नमः। हरिः ॐ मा जुञ्जानाः प्रथमं मानस्तत्वा या साविता धियाः अग्नेर्ज्योतिर्नीचा जा पृथिव्या अधिया भारत जुक्ते नामानासा वायन्देवस्या सावितुः सावे स्वर्गीया या शक्तिया जुक्त्वा या साविता देवान् स्वर्जातो धिया दिवं मा बृहज्योतिः कारिख्याताः साविता प्रासुवातीतान्न जुञ्जाते मान उता जुञ्जाते ध्येयो विपरा विपरस्या बृहतो विपश्चिताः विहोत्रा दधे वायुना विदेक इन्माहि देवस्या सावितुः पारिष्टुतिः जुजेवां ब्रह्मा पूर्व्यन्नामो भिर्विश्लोक एतुपथिये वासुरेः शृण्वन्तु विश्वे अमृतस्या पुत्रा आये धामा निदिव्या नीतस्थुः जस्य परायाणामन्वन्य इदियायुर्दे वा देवस्या महिमा नमो जाः पार्थिवा निब्बिमामे स एतासो राजाग्ंसि देवाः साविता माहितवीना देवा साविताः प्रासुवाजजियं प्रासुवाजजियापातिं भागाय दिव्यो गन्धर्वाः केतापुः केतन्नाः पुनातुवाचस्पातिर्वाचन्नाः स्वादातु इमन्नो देवा सावितर्जजियं प्राणाय देवा वियज्ञ साखी विदग्ं सतराजितं धानाजितगुसुवर्जितं मा ऋचास्तोमग्ं सामर्धाय गायतरे णाराथन्तारं बरेहद्गा यतरावर्ता निस्वाहा देवस्यतुवा सावितुः प्रासावेस्विनोर्बाहुभियां पूष्णो हस्ताभियां आदादे गायतरे नच्छन्दासाङ्गेरसुवत् पृथिव्याः साधस्था दग्निं पूरीख्यामं गीरसुवादा भारतरयिष्टुभे नच्छन्दासाङ्गीरसुवाता अभ्रीरासेनार्जासितुवाया
वायामग्निं साके माखानीतुं साधस्थ आ जागाते नच्छन्दासाङ्गिरसुवात हस्त आधाया सावीता बिभ्रादभृगं हिरण्यायीमा अग्निर्ज्योतिर्नीचा पृथिव्या अद्या भारादा नुष्टुभे नच्छन्दासाङ्गिरसुवात प्रातुर्तं वाजिनाद्रावब्बारिष्ठा मानुषं वातं मा दिवि ते जन्मा पारामामन्तारिक्षेतावानाभिः पृथिव्यामाधियो निरीत जुञ्जाथाग्रासाभं जुवामस्मिन्यामे व्रेखण्वासु अग्निं भारन्तामस्मायुवं जोगे जोगे तावस्तारं वाजे वाजे हवामहे शाखाय इन्द्रामूताये प्रातुर्वन्नेहिज्याविकरा मन्नासस्ते रुद्रस्यागा णापतियं मायो भूरेहि उर्वन्तारिक्षं वेहिस्वस्ति गव्यो तेरा भाया निकृण्वन् पूष्णा सायुजा साहा पृथिव्याः साधस्थादग्निं पूरीख्यामं गिरसुवादा भाराग्निं पूरीख्यामं गिरसुवादच्छेमोऽग्निं पूरीख्यामं गिरसुवद्भारिख्या माहा अन्वग्निरुखासा मगरा मखिया दन्वाहा निपराथा मोजाता वेदाः आनुसूर्जसिया पूर्तरा चारश्मीनानुदिया वा पृथिवी आतातन्थ आगतियव्वाजियधुवानग्ं सर्वामृधो विधुनुते अग्निं साधस्थे माहाति चक्षुखा नीचिकीसाते आक्रम्यव्वाजिन् पृथिवी मग्निमिच्छारुचा तुवं भूम्यावृतुवा यानो ब्रूहि जाताः खाने मातं वायं द्यौस्ते पृष्ठं पृथिवी साधस्थामाक्तुमान्तरिक्षग्ं सामुद्रो जोनिः विखियाया चक्षुखा तुवामाभितिष्ठा प्रेतन् नियाताः उत्क्रामामाहते सौभागायास्मादास्थाना द्राविणोऽब्दावाजिन्ना वायगुसियामासु मातौ पृथिव्या अग्निखनन्त उपस्थे अस्या उदक्रामी द्राविणो दाव्याज्यर्वाकाः सुलोकगुं सुकरेतं पृथिव्यां ताताः
खाने मा सुप्राति कामग्निगुसुवो रुहाणा आधीना कामुत्तमम् आतुवाजे घर्मी मानासा घृते न प्रातिक्षीयन्तं भुवानानि विशुवा प्रेथुन्तिरश्चाबायासा बृहन्तं वियाचिष्ठामन्नै राभासन्दरेशानम्मा आविसुवाताः प्रतियञ्चञ्जिघर्म्या रक्षासा मानासा तज्जुखेत मर्जसरीस्प्रेहा यद्वर्णो अग्निर्नाभिमृशे तन्वाजर्भूराणाः पारिवाजापातिः कावीरग्निर्रेहवियान्यकरामीता दाधद्रत्नानि दासुखे पारितुवाग्ने पुरं वायं विप्रज्ञ साहस्या धीमहि धरेखदुवर्णं दिवे दिवे हन्तारं भङ्गुरा वाताम्मा त्वामग्ने दियुभिस्तुवामा सुसुक्षाणिस्तुवा मद्भ्यस्तुवामस्मानस्पारि त्वं बाणेभ्यस्तुवामो खाधेभ्यस्तुवन्नरेणा नृपाते जायसे शुचिः देवस्यतुवा सावितुः प्रासावेश्विनोर्बाहुभियां पूष्णो हस्ताभ्यां पृथिव्याः साधस्थादग्निं पुरीक्ष्यामं गेरसुवत्खानामि ज्योतिखमन्तन्तुवाग्ने सुपराति कामाजसरेणा भानुना देदियातं सेवं पराजाभ्यो हिग्गुं सन्तं पृथिव्याः साधस्थादग्निं पुरीक्ष्यामं गेरसुवत्खानामाः आपां पृष्ठामासीजो नीरग्नेः सामुद्रामाभीताः पिन्वामानं वर्धामानो माहाम् आचापुक्कारे दिवो मात्राया वारिम्णा प्राथसुवा सर्माचस्थो बर्माचस्थोच्छिदरे बाहुले उभे व्याचसुवाति संवासाथाम्बरेतामग्निं पुरीक्ष्यं संवासाथागुसुवर्वेदा समीचे उरासाक्तमाना अग्निमन्तर्बारिख्यन्ते जियो तिखमन्तामाजसरामीत पुरीक्ष्यो विसुवा भारा आथर्बातुवा प्राथामो निरामन्थादग्ने तुवामग्ने पुक्कारा ददियाथर्बा निरामन्थाता मूर्धनो विश्वस्यब्बा घाताः तामुत्वा दधियङ्ग्रेषेः पुतर ईधे आथर्बाणाः वृतराहाणं पुरन्दरं तामुत्वा पाथियो
व्रेखा सामीधे दस्यो हन्ता मम्मा धनञ्जयज्ञ राणे राणे सेदाहोताः स्व उलोके चिकितुवांसा दाया जजियज्ञ सुकरे तस्याजो नौ देवावीर्देवान् हविखा जाजास्यग्ने बृहद्या जामा नेबायोधाः निहोताः तरेखादाने वेदानस्तुवे खोदी देवाम् आसादत्सु दक्षाः आधबदबरातपरामातिर्वासिष्ठाः साहस्रम्भाराः शुचिजिह्वो अग्निः षड्गंसेदसुवामाहाम् आशीषो च सुवादेवावे तामाः विधूमामग्ने आरुखं मीये धियाश्रे जपरासस्ता दारे सातम्मा आपो देवी रूपाश्रे जामाधुमाते रायक्ष्मायपराजाभियाः तासामास्थाना दुज्जेहातामो खाधायाः सुपिप्पालाः सन्ते वायुर्मातारिषुवा दधातु तानाया हृदयञ्जद्वेकस्तम्मा जो देवानाञ्चारासिपराणाथे नाकस्मयी देवब्बाखाडस्तु तुभियम्मा सुजातो ज्योतिखा साहसर्मब्बारु थामा सादत् स्वाहा वासो अग्ने विसुवरूपज्ञ संवियाय सुवव्वे भावसो उदुतिष्ठस्वधुवारावानो देव्या धिया दृशे चाभासा बृहता सुसुक्वा नीराग्ने जाहि सुसस्तिभिः ऊर्ध्वा ऊखुण ऊताये तिष्ठा देवो नासावीता ऊर्ध्वो बाजस्या सानीता जादञ्जेभिर्बा गद्भिर्विह्वायामाहे सा जातो गर्भो आसीरो दस्यो रग्ने चारुर्विभ्रेता ओ खाधीखो चितराः शिशुः पारितामागुस्यक्तोन्प्रामातृभियो आधेनिकरादद्गाः स्थिरो भावबीडुवङ्ग सुरभावबाजियर्वन्ना प्रेथुर्भावासुखादस्तु वामग्नेः पूरे खावाहाणाः शिवो भावपराजाभ्यो मानुखेभ्यस्तु वामङ्गेराः मादिया वापरेथेवे आभिशोचेर्मान्तारिक्षम्मा बानस्पातीन्ना प्रैतुब्बाजे कानिकरादन्ना नादद्राभासाः पतुवा भारन्नग्निं पुरेख्यम्मापाद्या युखाः पुरा व्रेखाग्निं वरेखाणं भारन्नापाङ्गर्भग्ं सामुद्रीयम् अग्न
आया हिव्वेताये रेतग्ं सतियाम रेतग्ं सतियामग्निं पूरेख्यामं गेरसुवद्भारामाः ओखाधायाः प्रातिमो दधुवामग्निमेतग्ं सेवामायन्तामभियतराजुखमाः व्यसियन् विश्वा आनीरा आमीवानिखिदन्न आपादुर्मातिञ्जाहि ओखाधायाः प्रातिगृभणीतापुखपावातीः सुपिप्पालाः आयम्बो गर्भारितवीयाः प्रक्तनगुं साधस्थामा सादाता वेपाजासा प्रेथुनासो शोचानो बाधसुवद्वीखो रक्षासो आमीवाः सुसर्माणो बरेहाताः सर्माणि सिया मग्नेराहग्ं सुहावसियपराणीतौ आपोहिष्ठामायो भुवस्तान ऊर्जे दाधाताना महेराणाया चक्षासे जो वाह सेवातामोरासस्तस्याभा जयाते हानाः उसाते रेवा माताराः तस्मा अरङ्गमामवो जस्यक्षाया यजिन्वाथा आपो जानायाथा चानाः मितरग्ं सग्ं सृजिया पृथिवीं भूमिञ्च सुजातञ्जातावे दासा मायक्ष्मा यतुवा सग्ं श्रेजामिपराजाभियाः रुद्राः सग्ं सृजिया पृथिवीं बरेहज्योतिः सामी धीरे ते खाम्भानुराजसर इच्छुकरो देवे खुरो चाते सग्गं सृष्टां वासुभिरुदरैर्धीरैः कर्मण्यामृदं हस्ताभ्यां मृदुवीं कृत्वासिनी वालीक्रेणोतु तां सिनीवाली सुकापर्दासु कुरीरासुवौ पासा सा तुभ्यामादीते महिजो खान्दाधा तु हस्तायोः ओखाङ्करेणो तु शक्तिया बाहुभियामादितिर्धिया माता पुत्रञ्जाथोपत्स्थे साग्निं बिभर्तु गर्भ आ माखस्या शिरोसे वासा वस्तु वा कृण्वन्तु गायत्रे णच्छन्दासाङ्गिरसवध्रुवा सिपरेथिव्यासीधाराया मायि पराजाग्रायस्पोखङ्गौ पतियज्ञं सुवेर्जज्ञं सा जातान्याजामानाया रुदरास्तु वा कृण्वन्तु तरैष्टुभे नच्छन्दासाङ्गिरसवध्रुवा सियन्तारिक्षामासीधा राया मायि पराजाग्रा यस्पोखङ्गौ पतियज्ञं
सुवीर्जग्ं सा जातान्याजामानाया द्वितीयास्तु वा कृण्वन्तु जागाते नच्छन्दासाङ्गिरसवद्रुवा सिद्धियो राशिधाराया मायिपराजाग्रायस्पोखङ्गौ पतियज्ञं सुवीर्जज्ञं सा जातान्याजामानायभिसुवेतु वा देवा वैषुवा नाराः कृण्वन्तु वा नुष्टुभे नच्छन्दासाङ्गिरसवद्रुवा सीदिशो सीधाराया मायिपराजाग्रायस्पोखङ्गौ पतियज्ञं सुवीर्जज्ञं सा जातान्याजामानाया आदित्यैरासनास्यादितिष्ठे बेलङ्गर्भृणातु कृत्वा यासा माहि मुखां मृन्मायिञ्जो निमग्नाये पुत्रेभ्यः प्रायच्छादादितिः श्रापायानीति वासावस्तु वा धूपायन्तु गायत्रे णच्छन्दासाङ्गिरसवद्रुद्रास्तु वा धूपायन्तु तरैष्टुभे नच्छन्दासाङ्गिरसुवादा द्वितीयास्तु वा धूपायन्तु जागाते नच्छन्दासाङ्गिरसुवद्विषुवेतु वा देवा वैषुवा नारा धूपायन्तु वा नुष्टुभे नच्छन्दासाङ्गिरसुवादिन्द्रस्तु वा धूपायातु वारुणस्तु वा धूपायातु विष्णुस्तु वा धूपायातु आदितिस्तु वा देवीभ्यस्तु वा देव्या वातिं पृथिव्याः साधस्थे अङ्गिरसुवत्खानतु वा वाटा देवानान्तु वा पत्नीर्देवीर्विसुवा देव्या वातिः पृथिव्याः साधस्थे अङ्गिरसुवद्दाधातुके धीखाणास्तु वा देवीर्विसुवा देव्या वातिः पृथिव्याः साधस्थे अङ्गिरसुवादाभिन्दाधा मुखे बारूतरीष्टु वा देवीर्विसुवा देव्या वातिः पृथिव्याः साधस्थे अङ्गिरसुवच्छ्रापायन्तु खेग्नास्तु वा देवीर्विसुवा देव्या वातिः पृथिव्याः साधस्थे अङ्गिरसुवत्पाचन्तु खे जानायस्तु वाच्छिन्नापतरा देवीर्विसुवा देव्या वातिः पृथिव्याः साधस्थे अङ्गिरसुवत्पाचन्तु खे मित्रस्याचारेखाणि धरेतो वो देवस्या सा नासिद्युं नञ्चितरसरावस्तामम्मा देवस्तु वा सावीतो दुवा पातु सुपाणिः स्वङ्गुरिः शुबाहुरुता शक्तिया अव्याथामाना पृथिव्या मासा देश आपरेणा
उत्थाया बृहति भवोदुतिष्ठद्रुवा तुवम्मा मितरयितान्त ऊखां पारिदादाम्याभितिया एखामाभेदे वासावस्तुवाच्छ्रन्दन्तु गायतरे नच्छन्दासाङ्गिरसवद्रुद्रास्तुवाच्छ्रन्दन् तुतरयिष्टुभे नच्छन्दासाङ्गिरसुवादा द्वितीयास्तुवाच्छ्रन्दन्तु जागते नच्छन्दासाङ्गिरसुवद्विषुवेतुवा देवा वैषुवा नारा आच्छ्रन्दन्तु तुवा नुष्टुभे नच्छन्दासाङ्गिरसुवात आकूतिमग्निं प्रायुजग्गुसुवाहा मनो मेधामग्निं प्रायुजग्गुसुवाहा चित्तं विजियातामग्निं प्रायुजग्गुसुवाहा वाचो विधृतिमग्निं प्रायुजग्गुसुवाहा प्राजापाताये मानवे सुवाहाग्नाये वै सुवा नाराय सुवाहा विसुवो देवस्याने तोर्मर्तो वोरेता सखियाम्मा विसुवो राय एखुदियातिदियोम्नं व्रेणीता पुखियासे सुवाहा मासुभित्था मासुरेखों बाधृकृणुब्बेराय सुवासु अग्निश्चेदङ्कारिखियाथाः दृग्गङ्गः सुवादे विप्रेथे विसुवस्ताय आसुरे माया सुवाधाया क्रेतासे जुष्टं देवेभ्य एदामाहस्तो हवियामारिष्टा तुवामुदेहे जजिये अस्मिन्ना द्वन्नाः सर्पेरासूतेः प्रक्तनो होता वरेण्याः साहसपुतरो अद्भुताः पार्ष्या आधेशंभतो वाराम अभियातारा जतराहामस्मिताम आव पारामस्याः पारावातो रोहिदसुव इहा गाहि पुरेख्याः पूर्परियोग्ने तुवन्तारामृधाः चादग्ने कानि चिदाते दारुणी दद्मासि सर्बन्तादस्तु ते घ्रेतन्तज्जोखसुवाजाविष्टिया जादत्ति जादत्युपा जिह्विका जदुवम्भरो आति सर्पाति सर्बन्तादस्तु ते घ्रेतन्तज्जोखसुवाजाविष्ठिया आहाराहारपरायावम्भरन्तो सुवाये वातिष्ठाते घा सामस्मये रायस्पोखेण सामीखा मादन्तोऽग्ने माते प्रातिवेशारेखाम्मा नाभा पृथिव्याः सामिधाने अग्नौरा यस्पोखाया बृहते हवामहे एरं मादम्बरेहा दुःखं जाजतरञ्जेतारामग्निं प्रेताना शुशासाहिं
जाहासेना अभितुवारीराव्या धीनिरुगाणा उताजेस्तेनाजे चातस्कारास्तास्ते अग्ने पेदाधाम्यासिये दग्गुष्टराभ्यां मालिं लोञ्चं यैस्तस्काराम् उता हानुभियागुस्तेनान् भागावस्ता स्तुवङ्खा दासुखादितान्ना जे जाने खुमालिं लावस्तेना सस्तस्काराब्बाने जे कक्षे कुवाघायावस्तास्ते दाधामि जम्भायोः जो अस्मभियामारातीयाद्यश्चानो दुवे खाते जानाः निन्दादियो अस्मान्धिप्सा सर्वं तमस्मासा कुरु सग्गुं शीतं मे ब्रह्मा सग्गुं शीतं वीर्जं बालं सग्गुं शीतं क्षत्रं जिष्णुजस्याहमस्मि पुरो हिताः उदेखां बाहु आतिरामुद्वर्चो आथो बालं क्षीणोमि ब्रह्माणा मितरानुन्नायामि शुवाम् आहम् अन्नापातेन्नस्यानो देह्यानामि वश्या सुखमीणाः प्रपरादातारन्तारिख ऊर्जन्नो देहिद्विपादे चातुखपादे ॐ हरिः ॐ मादृशानः। बोलिए वेद पुरुष भगवान की जय।